मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं य श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा निर्भिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं य श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा निर्भिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्री ऋणमोचक मंगल स्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक लोहितो लोहिताक्षश्च सामंगना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं य श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेषमृणमाशु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मन तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्य स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक लोहितो लोहिताक्षश्च सामंगना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं य श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेषमृणमाशु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मन तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये ह्यपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये ह्यपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान् भक्त वत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान् भक्त वत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना। तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः, ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं, महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर, धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः, वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं, कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारकस्येतत्पठनीय सदा नृभिः, न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल, त्वां नमामि ममाशेषऋणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मन, तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः, ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं, महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्री ऋणमोचक सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर, धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः, वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं, कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारकस्येतत्पठनीय सदा नृभिः, न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल, त्वां नमामि ममाशेषऋणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्या भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्रीऋणमोचक मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारकस्य तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेषमृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो जुवा। इति श्रीऋणमोचक मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारकस्य तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेषमृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यव भयकलेश। मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचक मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचक मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्त वत्सल। त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचक मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा नृभिः न तेषा भौमजा पीडा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचक मङ्गलस्तोत्रं सम्पूर्णम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तया तत्पठनीया सदा निर्भी नाते सा भौमजा पीड़ा स्वलापापी भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मन तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। ये वीर्द्वादशभिः श्लोकर्य स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदोजुआ। इति श्री ऋणमोचक मंगलस्तोत्रं संपूर्णम्। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामंगना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनंदन। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं य श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रमङ्गलकारक तत्पठनीया सदा निर्भी नाते सा भौमजा पीड़ा स्वलापापी भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मन तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। ये वीर्द्वादशभिः श्लोकर्य स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदोजुआ। इति श्री ऋणमोचक मंगलस्तोत्रं संपूर्णम्। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामंगना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनंदन। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं य श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्र मंगलकारक तत्पठनीया सदा निर्भी न तेषा भौमजा पीड़ा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकय सर्वकर्म विरोधक। लोहितो लोहिताक्षश्च सामङ्गना कृपाकर धरात्मज कुजो भौमो भूतिदो भूमिनन्दन। अंगारको यमश्चैव सर्वरोगापहारकः वृष्टो कर्तापहर्ता च सर्वकाम फलप्रद। एतानि कुजनामनि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्र मंगलकारक तत्पठनीया सदा निर्भी न तेषा भौमजा पीड़ा स्वलापापि भवति क्वचित्। अंगारक महाभाग भगवान भक्त वत्सल त्वां नमामि ममाशेष मृन्मासु विनाशय। ऋण रोगादि दारिद्र्यं ये चान्ये हैपमृत्यव भयकलेश मनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्र दुरार्ध्य भोगमुक्तिजितात्मना तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्खस्नात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋण दारिद्र्य दुःखेन शत्रुणा च भयात्। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति हैपरो धनदो जुवा। इति श्रीऋणमोचक मंगलस्तोत्रं सम्पूर्णम्।